अथ श्री गणेशाष्टकम्। गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनीचक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम्। अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं। विविधमणिमयूखै शोभमानं विदूरे कनककरचितचित्रं कण्ठदेशे विचित्रम्। दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारं। दुरितगजममन्दं वारुणी चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं। दधति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दम्। त्रिनयनयुतफाले शोभमाने विशाले मुकुटमणिसुडाले मौक्तिकानं च जाले धवलकुसुममाले यस्य शिरणः सताले गणपतिमभिवन्दे सर्वदा चक्रपाणे। वपुषे महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं तस्य चोर्ध्वत्रिकोणम्। गजमितदलपद्मं संस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे। वरदविशदशक्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चिन्तसंस्थं। सबलकुटिलशुण्डं चक्रतुण्डं द्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डम्। कल्पद्रुमाधस्थितिकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्ररूपं यः पूजयेत् तस्य समस्तसिद्धिः। व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां सश्रियमश्नुते। अथ श्री गणेशपञ्चरत्नम्। मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम्। अनायकैकनायकं विनाशि देवदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरं। सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं। प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं। हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युतैपि सोचिरात्। मुदाकराक्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम्। अनायकैकनायकं विनाशिते भदैत्यकं
नता शुभाशुनाशकं नमामि तं विनायकम्। अथ श्री एकदन्त शरणागति स्तोत्रम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगत् वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः
तमेकदन्तं शरणं व्रजामः यदा यया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदा यया शैलगणाः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदा यया शेषधराधरो वै यदा यया मोहप्रदश्च कामः यदा यया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदा यया वाति विभाति वायुः यदा ययाग्निर्जठरादिसंस्थः यदा ययेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तं तदा यया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः सतानुवाच प्रीतात्मा देवर्षीणां स्त्वेन वै एकदंस्तो महाभागो देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्फीतं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादिनी राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनीचक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिनाहस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं विविधमणिमयूखै शोभमानं विदूरे कनककरचितचित्रं कण्ठदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारं दुरितगजममन्दं वारुणी चैव वेदं
विदितमखिनलनादं नृत्यमानन्दकन्दं दधति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिनयनयुतफाले शोभमाने विशाले मुकुटमणिसुडाले मौक्तिकानं च जाले धवलकुसुममाले यस्य शिर्णः सताले गणपतिमभिवन्दे सर्वदा चक्रपाणे वपुषे महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं तस्य चोर्ध्वत्रिकोणं गजमितदलपद्मं संस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदशक्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चिन्तसंस्थं सबलकुटिलशुण्डं चक्रतुण्डं द्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं कल्पद्रुमाधस्थितिकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्ररूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां सश्रियमश्नुते। अथ श्री गणेशपञ्चरत्नम् मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशि देवदैत्यकं नताशुभासुनाशकं नमामि तं विनायकं न तेतरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्त्यामि सन्ततम् महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युतैपि सोचिरात् मुदाकराक्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशि देवदैत्यकं नताशुभासुनाशकं नमामि तं विनायकम्। अथ श्री एकदन्त शरणागतिस्तोत्रम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्यबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं
तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगत् वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुः यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तं तदाज्ञया सर्वमिदं विभाति
अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति। अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः। सतानुवाच प्रीतात्मा देवर्षीणां स्त्वेन वै एकदंस्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्फीतं। भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम्। यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं। भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं। मारणोच्चाटनादिनी राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता। एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनीचक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम्। अखिलमलविनाशं पाणिनाहस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं। विविधमणिमयूखै शोभमानं विदूरे कनककरचितचित्रं कण्ठदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारं। दुरितगजममन्दं वारुणी चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं दधति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं। त्रिनयनयुतफाले शोभमाने विशाले मुकुटमणिसुडाले मौक्तिकानं च जाले धवलकुसुममाले यस्य शिरणः सताले गणपतिमभिवन्दे सर्वदा चक्रपाणे। वपुषि महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं तस्य चोर्ध्वत्रिकोणं गजमितदलपद्मं संस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे। वरदविशदशक्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चिन्तसंस्थं सबलकुटिलशुण्डं चक्रतुण्डं द्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं।
कल्पद्रुमाधस्थितिकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्ररूपं यः पूजयेत् तस्य समस्तसिद्धिः। व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां सश्रियमश्नुते। अथ श्री गणेशपञ्चरत्नम्। मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशि देवदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्त्रकान्तिकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्त्यामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युतैपि सोचिरात्। मुदाकराक्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशि देवदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। अथ श्री एकदन्त शरणागतिस्तोत्रम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्यबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितनादकेन
सुषुप्तिसंज्ञं रचितं जगत् वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुः यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः। यदन्तरे संस्थितमेकदन्तं तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः। सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। कृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः सतानुवाच प्रीतात्मा देवर्षीणां स्त्ववेन वै एकदंस्तो महाभागो देवर्षीन् भक्तवत्सलः। एकदन्त उवाच
स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्फीतं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादिनि राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनीचक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिनाहस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं विविधमणिमयूखै शोभमानं विदूरे कनककरचितचित्रं कण्ठदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारं दुरितगजममन्दं वारुणी चैव वेदं विदितमखिनलनादं नृत्यमानन्दकन्दं दधति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिनयनयुतफाले शोभमाने विशाले मुकुटमणिसुडाले मौक्तिकानं च जाले धवलकुसुममाले यस्य शिरणः सताले गणपतिमभिवन्दे सर्वदा चक्रपाणे वपुषि महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं तस्य चोर्ध्वत्रिकोणं गजमितदलपद्मं संस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदशक्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चिन्तसंस्थं सबलकुटिलशुण्डं चक्रतुण्डं द्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं कल्पद्रुमाधस्थितिकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्ररूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां सश्रियमश्नुते। अथ श्री गणेशपञ्चरत्नम् मुदाकरात्मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशि देवदैत्यकं नताशुभासुनाशकं नमामि तं विनायकं न ते तरातिभीकरं नवोधितार्कभास्वरं न मत्सुरारिनिर्जरं नताधिकापदुद्धरं
सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात् परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तिमन्त्रकान्तिकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततं महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युतैपि सोचिरात् मुदाकराक्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिदेवदैत्यकं नताशुभासुनाशकं नमामि तं विनायकम्। अथ श्री एकदन्त शरणागतिस्तोत्रम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्यबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः
त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुः यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तं तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः कृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः सतानुवाच प्रीतात्मा देवर्षीणां स्त्ववेन वै एकदंस्तो महाभागो देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्फीतं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादिनि राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं यः
श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च। गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनीचक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसं विविधमणिमयूखै शोभमानं विदूरे कनककरचितचित्रं कण्ठदेशे विचित्रं दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारं दुरितगजममन्दं वारुणी चैव वेदं विदितमखिनलनादं नृत्यमानन्दकन्दं दधति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दं त्रिनयनयुतफाले शोभमाने विशाले मुकुटमणिसुडाले मौक्तिकानं च जाले धवलकुसुममाले यस्य शिरणः सताले गणपतिमभिवन्दे सर्वदा चक्रपाणे वपुषे महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं तस्य चोर्ध्वत्रिकोणं गजमितदलपद्मं संस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविशदशक्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चिन्तसंस्थं सबलकुटिलशुण्डं चक्रतुण्डं द्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं कल्पद्रुमाधस्थितिकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमत्यद्भुतचित्ररूपं यः पूजयेत् तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं नृणां पठतां दुःखनाशाय विद्यां सश्रियमश्नुते। अथ श्री गणेशपञ्चरत्नम् मुदाकरात्मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशि देवदैत्यकं नताशुभासुनाशकं नमामि तं विनायकं न तेतरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्त्ययामि सन्ततं
महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युतैपि सोचिरात् मुदा कराक्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिदेवदैत्यकं नताशुभासुनाशकं नमामि तं विनायकम्। अथ श्री एकदन्त शरणागतिस्तोत्रम्। देवर्षय ऊचुः सदात्मरूपं सकलादिभूतं मयायिनं सोऽहमचिन्त्यबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। समाधिस्थं हृदि योनिनां यं प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विशालयुक्तां प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूत स्वमायया सञ्चरितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसन्ध्यं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वप्नं तपसा गणेशं सुसिद्ध्यरूपं विविधं बभूव सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया तेन त्वया हृदिस्थं तथा सुसृष्टं जगदंशरूपं विभिन्नजाग्रन्मयमं प्रमेयं तमेकदन्तं शरणं व्रजामः। तदेव जाग्रद्दजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः। सदैव सृष्टिप्रकृतिस्वभात तदन्तरे त्वं च विभासि नित्यं धिया प्रदाता गणनाथ एकः तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै
भ्रमन्ति नित्यं स्वविहारकार्या तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाज्ञा त्वदाज्ञया पालक एकविष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञयापः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृतः समुद्रः तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यं यदाज्ञया शैलगणः स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुः यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्तं तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं यः तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन सान्ध्यं प्रकुर्वते कः स्तवनेन स्तोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः कृत्समद उवाचः एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्टिभावं प्रपद्यैव न नृत्युर्हसंयुतः सतानुवाच प्रीतात्मा देवर्षीणां स्त्ववेन वै एकदंस्तो महाभागो देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः किल वरदोऽहं वृणुतवो दास्यामि मनसि स्फीतं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादिनी राजबन्धादिकं च यत् पठत्वां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं यः श्लोकानेवैकविंशतीन् पठेच्च हृदि मां स्मृत्वा दिनादित्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च।